ॐ नमः शिवाय। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमण्डप उतोत इषवे नमः। नमस्ते अस्तु सर्वणे बाहुभ्यामुदते नमः। यात इषस्तिपतमा शिवं बभूवते धनुः। शिवाशरस्यायातवतया नो रुद्रमृडया। याते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः। यामिषं गिरिशन्तहस्ते बिभर्त्यस्तवे। शिवाङ्गिरित्रतां कुरु माहि गोसी पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यथा नस्तर्भमित्यगदजक्ष्मको सुमना असत्। अध्यवाचरधिभक्ता प्रथमो दैव्याभिषक्। अहेतुश्च सर्वा जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रा अरुणबुधबभ्रुस्सु मङ्गलः। ये चेमागो रुद्रा अभिता दिक्षुस्त्रिताः सहस्रशो वैशाखो हेड ईमहे। असौ जापसत्पतिनीलग्रीवा विलाहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वाभूतानि सदृष्टा मृडयादिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथ जय अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्चधन्वरस्तमुभयोरार्तियोर्ज्याम्। याश्च ते हस्त इषवः पराता भगवावप। अवतत्यधनुस्त्वं सहस्राक्ष शते सुधे। निशीर्यशल्यानां मुखा शिवा नस्तुमना भव। विद्यन्धनुः कपर्दिना विशल्या मानवागुभूत। अनीशन्नस्येषव आपुरश्च निषङ्गतिः। याते हेतुर्मीढुष्टभ हस्ते बभूवते धनुः। तयास्मान् विश्वतस्तमयक्ष्मया परिभुज। नमस्ते अस्तायुधायानातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इषुधिस्तभारे अस्मन्निधेहि। ॐ नमो हिरण्यबाघवे सेनान्ये दिशान्यपतये नमः। नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः। नमस्तस्मिञ्जराजद्विषीमते पथीनां पतये नमः। नमो बभ्रुषाय विव्याधिनीनां पतये नमः। नमो हरिकेशायापवीतिने पुष्टानां पतये नमः। नमो भवस्य हेत्कीरकतां पतये नमः। नमो रुद्राय तथाविधे क्षेत्राणां पतये नमः। नमः सूताय। हन्तायाहन्ताय वनानां पतये नमः। नमो राभिदाय स्थपतये वृक्षाणां पतये नमः। नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमः। नमो भवन्तये वारिवस्कृतायौषधीनां पतये नमः। नम उच्चैर्घोषायाक्रन्दयते पत्नीनां पतये नमः। नमः कृत्स्नवीताय धापते सत्तनां पतये नमः। ॐ नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमः। नमः ककुभाय निशङ्किनी स्तेनानां पतये नमः। नमो निशङ्किण इषुधिमते तस्कराणां पतये नमः। नमः पञ्चते परिपञ्चते स्तायूनां पतये नमः। नमो निचेरवे परिचरायारण्यानां पतये नमः। नमः सुकापिभ्यो जिघागुंसद्भ्योमुष्णतां पतये नमः। नमो सिमद्भ्यो नक्तञ्चरद्भ्यकृन्तानां पतये नमः। नम उष्णीषिणे गिरिजराय कुलुञ्चानां पतये नमः। नम इषुमद्भ्यो सल्वाभिभ्यश्च वो नमः। नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमः। नम आयुच्छद्भ्यो वो नमः। नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमः। नम आसीनेभ्यश्च यानेभ्यश्च वो नमः। नमः स्वपद्भ्यो यानेभ्यश्च वो नमः। नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः। नमः सभाभ्यः सभापतिभ्यश्च वो नमः। नमो अस्येभ्योऽष्टपतिभ्यश्च वो नमः। ॐ नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमः। नम उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमः। नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमः। नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः। नमो गणेभ्यो गणपतिभ्यश्च वो नमः। नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः। नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः। नमो रथिभ्यो रथेभ्यश्च वो नमः। नमो रथेभ्यो रथपतिभ्यश्च वो नमः। नमः सेनाभ्यः सेनानिभ्यश्च वो नमः। नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः। नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः। नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः। नम इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमः। नमो मृगजुभ्यः स्वनिभ्यश्च वो नमः। नमः श्वभ्यश्वपतिभ्यश्च वो नमः। ॐ नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेषुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च। नम आशवे च जिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्ण्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः साभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्राव्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नमः शूराय चापभिङ्घते च नमो भग्निने च वरूथिने च नमो बिल्बिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च। ॐ नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृशाय च नमो दूताय च प्रहिताय च नमो निशङ्किणे च शुचिमते च नमस्तीक्ष्णेशवे च जुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूत्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भत्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्रियाय च तप्याय च नमो पात्याय च रेष्मियाय च नमो वास्तव्याय च वास्तुवाय च। ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्काय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नम आतार्याय च साध्याय च नमः शक्याय च हेन्याय च नमः निकत्याय च प्रवाह्याय च। ॐ नमः हिरण्याय च प्रपथ्याय च नमः किंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसंयाय च रजस्याय च नमः शिष्याय च हरित्याय च नमो लाप्याय च लभ्याय च नमः पूर्याय च सूर्याय च नमः पण्याय च पर्णसिद्ध्याय च नमः बगुरमाणाय चाभिघ्नते च नम आखिरते च प्रखिरते च नमो वक्किरिकेभ्यो देवानां हृदयेभ्यः नमो विक्षीणकेभ्यो नमो विजन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः। प्रतापे अन्धसस्पते दरिद्रं नीललोहिता। एषां पुरुषाणामेषां पशूनां माभेर्मारोमो येषां किञ्च नाममति या ते रुद्रशिवा तनूः शिवा विष्णुः शिवा रुद्रस्य भेषजीतया नामृतजीवसे। इमागो रुद्राय तपसे कपर्दिनी क्षयद्वीराय प्रभरामहे मतिम्। यथा नस्तमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मनातुरम्। मृडानो रुद्रोतनामयस्कृधि क्षयद्वीराय नमसा विधेमते। यच्छं च चास्तमनुराजते पिता तदस्यामतव रुद्रप्रणीतौ। मानमहान्तमुदमानो अर्भकं मानवक्षन्तमुदमानवक्षितम्। मानावधीः पितरं मातमातरं प्रियामानस्तनुवारुद्ररीरिषः। मानस्तोकेतरजे मान आयुषि मानो गोषु मानो अस्तेषु रीरिषः। वीरान्मानो रुद्रभावितापधीर्हविष्मन्तो नमसा विधेमते। आरात्ते काघ्नमुदपूरुषघ्ने क्षयद्वीरारसुं नमस्मे ते अस्तु। रक्षा च नो अर्जनेव ब्रूह्यथा जनश्चर्म यच्छन्त्यपर्घाः। स्तुहि श्रुतं कर्तसदं युमानं मृगं न भीममुपहत्तमुग्रम्। मृडाचरित्रे रुद्रस्तपानो अन्यन्ते अस्मन्निपपन्तु सेनाः। परिणा रुद्रस्य हेतुर्वृणक्तुपरिद्वेषश्चतुर्मतिरघाजो। अवस्थिरा भगवद्यस्तनुष्वमीभ्यस्तोकायतनयाय मृडय। मीषुष्टमशिवतमसि पानः सुमना भव। परमे वृक्षायुधौ निधाय कृत्यं वसान आचर पिनाकं बिभ्रतागहि। विकिरित विलोहित नमस्ते अस्तु भगवः। यास्ते सहस्रं हेतशोऽन्यमस्मन्निवपन्तु ताः। सहस्राणि सहस्रधा बाहुवास्तव हेतयः। तासामीशाना भगवः पराचीना मुखाकृति। सहस्राणि सहस्रशो ये रुद्राधिभूम्याम्। सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम्। येषाकं सहस्रयाजने वधं बालितन्मसि। अस्मिन्महच्चर्णवेऽन्तरिक्षे भवाधि। नीलग्रीवास्तिकण्ठाश्चर्वा अधः क्षमाचराः। नीलग्रीवास्तिकण्ठादिवगो रुद्रा उपश्रिताः। ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः। ये भूतानामधिपतया विशिखासः कवर्तिनः। ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान्। ये पथां पथिरक्षयैलभृताय ये तीर्थानि प्रचरन्ति सुखापन्तानि शङ्किनः। य एतावन्तश्च भूयागुंसश्च ऋषो रुद्रावितस्थिरे। तेषागुं सहस्रयाजने वधन्मानि तन्मसि। मम रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिविजेषामन्मन्मातो। वर्षमिषभस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोद्वास्तेभ्यः नमस्ते नामृडयन्तु तेयं विस्मायश्च नोद्वेष्टितं भोजं भेददामि। त्र्यम्बकं विरामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मक्षीयमामृतात्। एते सहस्रमजितं पाशाभृत्या पर्यायहन्तवे। तान् यज्ञस्य मायया सत्त्वानवयजामहे। मृत्यवे स्वाहा मृत्यवे स्वाहा। प्राणानां ग्रन्थिरधिरुद्रोमाविशान्तकः। तेनान्येनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो। ॐ शान्ति शान्ति शान्तिः। ॐ नमः शिवाय। ॐ। विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः। जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रजतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्तरश्च मे श्लोकश्च मे श्रावश्च मे स्तुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तं च म आदूतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे ओजश्च मे सहश्च म आयुश्च मे जना च म आत्मा च मे तरूश्च मे शम्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परूषि च मे ॐ ज्यैष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे देवा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे त्रागुजा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे चरिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुखं च मे सुपथं च मे अर्थं च परिद्धिश्च मे कृतं च मे कृत्युश्च मे मतिश्च मे सुपतिश्च मे ॐ शं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे पश्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेपश्च मे सतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च म अर्धं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुदिनं च मे ॐ ऊर्ज मे सूनुता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सख्यश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे चैत्रं च म औद्भिज्यं च मे रयिश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे ऊयवाश्च मे अन्नं च मे क्षुच्च मे व्रीहयश्च मे जवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे ॐ अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे तपुश्च मे श्यामं च मे लोहं च मे कृष्ट म आपश्च मे वीरुधश्च म ओषधयश्च मे कृष्टपच्चं च मे कृष्टपच्चं च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्ता वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे धश्च म एमश्च म इतिश्च मे गतिश्च मे ॐ अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्यनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे ॐ अग्निश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च मे उपागुंसिश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे। मैत्रावरुणश्च म आश्विनश्च मे प्रस्थानश्च मे शुक्रश्च मे मन्दी च म आग्रजनश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म अर्धिग्रहाश्च मे दिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे औष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे ॐ इध्वश्च मे बर्हिश्च मे वेदिश्च मे धिष्णिजाश्च मे सृजश्च मे तमसाश्च मे ग्रावाणश्च मे स्वरवश्च मौपरवाश्च मे ऋषभणे च मेन्द्राणकलशश्च मे वायव्यानि च मे भूतभृच्च म आधवनीयश्च म आग्नीध्रं च मे अविद्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे वभृतश्च मे स्तकाकातश्च मे ॐ अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे गतिश्च मे गतिश्च मे द्यौश्च मे सप्तरेरङ्गुलयोतिषश्च मे यज्ञेन कल्पन्ता वृक्ष मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे होरात्रयो पृष्ट्या बृहद्रसन्तरे च मे यज्ञेन कल्पेताम्। ॐ गर्भाश्च मे वत्साश्च मे द्विजविश्च मे द्व्यभी च मे वाच्च मे ऋचौही च मे पञ्चाविश्च मे पञ्चापी च मे त्रिवत्सश्च मे त्रिवत्सा च मे ऋजवाच्च मे त्रियोही च मे पश्चवाच्च मे पस्थोही च मभुक्षा च मे वशाचमर्षभश्च मे वेगच्च मे रज्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रो यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक्यज्ञेन कल्पतामात्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम्। ॐ एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुस्रश्च मे ष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे पादश्च प्रसवश्चापितश्च क्रतुश्च शुभश्च मूर्धाजव्यश्चियश्चान्त्याजनश्चाङ्गश्च भुवनश्च भुवनश्चाधिपतिश्च। ॐ क्रीडादे बहूर्मुनिर्यज्ञनीर्बृहस्पतिरिक्तामदानी समुद्रश्च देवाः प्रवाजपृथिविमातृ मामाजिगोसीर्मधुमनिष्ये मधुजनिष्ये मधुभक्ष्याभि मधुवदिष्याभि मधुमतीं देवेभ्यो वाचमुद्यासकम् शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायी पितरानुमदन्तु। ॐ शान्ति।